सर्गं सर्वं तच्चभाप्यं उताम्रो तत्त्वशेषानो यदनन्नातिरोहरि एतावानस्य महिमातो न्यायसं पुरुषः पादस्य विश्वभूतानि तकारस्य मन्दरे यथादुर्भवत् पुरुषः पादस्य नमः ततो विश्वग्रामस्य समानसने अभे नतो वीराधरायत विराजो अभिपुरुषः सजातो अकेरजातं पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवयज्ञवदन्नत वसान अभ्यनं पुरुषं पदो तज्जज्ञं महेश प्रत्यं पुरुषं जातमकृतः येन देवा एदन्न साध्यार्षयश्चदे तस्मादज्ञ सर्वभूतः संवृतं प्रसदाज्यम् असोतः चक्रे वायव्यानारण्यक्रम्यश्चदे तस्मादज्ञ सर्वभूतः ऋतः सामान्ये च गिरे छन्दाक्षि च गिरे तस्मादस्वा अजायन्त जगे च भयायतः गावो जगिरे तस्मादाचा अजायः यत्पुरुषं यदजो कतिजाभ्य कल्पयन् मुखं किमस्य बाहो किमरो पादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः गुरुदरस्य निर्भयस्य मभ्यां शुद्राजायत चन्द्रमाः मनसा जातो चक्षुषोर्ज এটা তেল হলা ফুল একজন তেল এটা এমনি নরই গিমিত ধরই বলতে সেই হিসাবে তৈরি ওখানে নাই ভাইকে ଶସ୍ୟ ପରିବାର କ'ଣ କହୁଛ କି ପଳେଇ ଆସିବ ଟି
ओम धर्माय नमः ज्ञानाय नमः वैराग्याय नमः नमः ब्रह्मण नमः